గోల్డెన్ డైమండ్స్ తరుగు తక్కువ బంగారం ఎక్కువ ఇప్పుడు మన వైజాగ్లో. सोमना अतते अध्यवदध्यास्तव धन्वने परिते धन्वनो अथो य इषुधिस्तवारे अय महादेव यत्रिजम्भकाय नमो हिरण्यबाहवे सेनाय पतये नमो नमो बाप्रे नमो नमो रुद्राय च तमः क्षत्रोभ्यः सङ्ग्रहीतृभ्यः तन्मरुद्भ्यश्च वो नमो नमो मृगवाय च दिगन्धाय च नमः नमो बृहते च वर्षीयते च नमो वृद्धाय जनाय च बुद्धिजाय च नमः सोऽभ्यलोहिता पुरुषाणामेषां याते इमागो मानस्तोकेतनाः सुहिष्वदङ्गर्तरुत्रस्तवानो अन्यं वेदस्य दुर्मतिरघायो पदान आचर पिनाकं बिभ्रदागहिरुद्रा अधिभूम्या गोदहस्रयोजने वधन्मा तन्मदीलग्रीवास्त्रिदिगण्धा विलोहिताः ये भूतानामधिपतयो विधिका यव्युधः ये तीर्थानि प्रजबर्हिश्च मे वेदिश्च मे धिक्नियाश्च मे सृजमे तेनुश्च आयुर्यज्ञेन कल्पता यज्ञेन कल्पता मात्मा यज्ञेन कल्पे देवासु तवाच पृथिवीमातर मामाहि गोगेर्मधुमनिष्ये मधुजनिष्ये मधुमक्ष्यामि मधुवदे देवत्यस्तादविदुप्रथमे अश्विनोर्भक्ति वैदज्येन सुम्नमेतु आभत्तूद्यस्य सन्दृशो जुजोत् इन्द्रः अग्नियागर्भनास्तानापत् ब्रह्मवत् यदायत्वा पवमानयन्तु ब्रह्मचारिण स्वाहा क्षमायन्तु ब्रह्मचारिण स्वाहा द्रुपदादिवेन्मोचानः स्विन्नस्नात्रीमलादिवा पूतं पवित्रेणेवाज्यं नित्यास्तेनुचरास्तमा सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यों तत्पुरुषाय विद्महे. And for more videos, please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share and subscribe to the channel. Congratulations, iDream. Subscribe to iDream. Subscribe to iDream. So subscribe to iDream Media. iDream ki iDream team andarki huge congratulations. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.